भाव्यं मा भूतामृत तुमशेषा नो यदन्नेनातिरोहति एता मानुष्य महिमा तो जायास्य पौरुगः पादोश्च विषमभूतानि त्रिपादस्यामृतं देवि त्रिपादोर्धौ दैत्पुरुघः पादोश्चेह भवद्पुनः ततो विक्वान्दक्रामत्सासनानसनेयवि ततो विराड जायत विराजो अधिपुरुघः अत्यरिच्यद पश्चाद्भूमिमतो पुरः सामानि जगिरे छन्दा गुंसि जगिरे जायुत्त समादजायत अजायन्दजेके चोभयादतः गावो हजगिरे तस्माज्जात अजावयः तं यज्ञं बर्हे क्षिप्रौ पुरुखं जातमग्रदशेन देवा अयजन्त साध्यारिकस्य यदपुरुखं ददोः कतिलाभ्यकलपयन्न मुखं किमस्यासि किं बाहो किमोरुपाद उच्चेते ब्रह्मणो समुखमासीद् बाहो राजन्यः कृतः ऊरु तदस्य जदवैषः पद्भ्यान्वं सूत्रो अजायत चन्द्रमा मनसो जातचक्षोः सूर्यो अजायत श्रोता द्वायुश्च प्राणश्च मुखा लग्नैरजायत नाभ्या आसीदन्तरिक्ष पुंसि सनोद्योः समावर्तत पदभ्यां श्रोता तथा लोकान्न कलभयन्न जलपुरुखेण हविका देव यज्ञमतान् मता वसन्तोषासीदासम् सारब्धमेः सप्तास्यासं परिधाय श्रेः सप्त सवेदाः कृताः ओखं वसों मा यज्ञेन यज्ञमयजं ददेवासानि धर्माणि प्रथम न्यासन्ना ते हनाकं महिमानः स चन्द्रयत्र पूर्वे साध्याः सन्ति देवाः अद्यः समृताः पृथिव्यैरसा च विश्वकर्मपालः समवर्तताग्रे तस्य तुष्टां विदधातुपमेते तन्मध्यस्य देवत्वमाजानमगरे वेदाहमेतं पुरुखं महान्तमादित्यवरणं तमसः परस्ता ततमेव विदित्या तु मृत्युमेति नान्यः पन्था विद्यते यनाय प्रजापतिश्चरति गर्भे अन्तर्जायमानो बहुधा विजायते तस्य योनिं परिपश्यन्ति धीरास्तस्मिन् सह कस्तूर्भुवनानि विश्वा देवेभ्य आदपतिजो देवानां पुरोहितः पूर्वो जो देवेभ्यो जातो नमो रुचाय ब्रह्माय रुचं ब्रह्माय नयन्द्रो देवा अग्रे तद्ब्रुवणम् तस्यैवं ब्राह्मणो विद्या तस्य देवा असन्वसे श्रीशते लक्ष्मीशवत्या अहोरात्रे वार्षे नक्षत्राणि रूपावस्विनो व्यासं इस्रान्नि काडामुं मै काड सर्वलोकं मै काड हरि ॐ मा आसो नो वृकवो न भीमो घनाघनः चोभरशरकरीणां संग्रन्दन निमिक एकवीर
सर्वं सेना अजयत् साकमिन्द्र संग्रन्दनेन निमिखेण जिष्णुना जुत्कारेण दुःश्रवणेन धिष्णुना तदिन्द्रेण जयतत सहद्वं युगुहस्तेन विष्णा सैकुहस्तैः सनिषाङ्गभिर्वसे सगुं सृषा सयुध इन्द्र गणेन सगुं सृषा अग्रधनवाना प्रदेला वीरस्ता बृहस्पते परिधीया रतेन चोह मित्रां कपवानमानः प्रमिदं सेना प्रमिदो जुदा जयन् स्माकमे दयुदारधान बलविज्ञा अस्थः वीरः प्रवीरः सहस्वान्वादिसहमान उग्रः अभिवीरो अभिसद्वासहोज जैत्रमेन्द्र रथमातिष्ठ गोविद प्रविदं गोविन्दं भद्रबाहुं जयन्तमजमा प्रमिणन्तमोजस इमगुंस जाता अनुवीर विद्यगुंसखायो अनुसगुं रवध्वम् अभिगोत्राणि सहसा गाहमानो दयो वीरः शतमान्युरेन्द्रः दुःसत्यवनः प्रीतनाखाडजुजुष्माकगुंसेन अभूतो प्रयोसो इन्द्र आसन्नेता बृहस्पतिर्दक्षिणाजज्ञः पुर एतु सोमः देवसेना मभिजयन्तिनां जयन्तिन मरुतो यत्क्रमः इन्द्रस्य विष्णो वरुणस्य राज्ञ आदित्यानां मरुत गुं शरद उग्रं महामनसां भुवन च वान गोको देवानां जयत मुद्धस्थात उत्तर्कायां कानां मनगुंसे उदद्रवदाहनवाजिनां वाजिनान्योद्रधा जयन्तं मन्दोधोकाः अस्माकमिन्द्रः समृते खुद्वजेऽस्माक या इखवस्ताज्जयन्तु वीरा उत्तरे भवन्तु स्मा उदेवा अवताह वेगो अमेधाञ्जि दम्रदिलो भयन्ते गृहाणङ्गण अभिप्रेहि अभिप्रेहि निर्धाश्चै शोकैरन्धेना मित्रास्तमसा सकन्तां मा अवसृष्टा परापत मित्रान् ब्रवद्वस ममेघाङ्गं जनोक्षेगः प्रेता जयत नर इन्द्रो वः ब्रावः सन्दुवाहवो नादृश्य यथा सदा असौ जासेना मरुदः परेथामभ्योति न ओजसा स्वर्धमान भाङ्गोः तपसा व्रतेन यदामि अन्यो अन्यन जान चत्रवाणा संवदति कुमारा विशिला तन्न इन्द्र बृहस्पतिरदिते सर्म यच्छन्तु ग्रामः वर्णाक्षादयामि सोमा स्वा राजा मृदे दानुवस्ता मुरोर्वरीयो वरुणस्ते क्रीडतो जयन्तु त्वानु देवा मदन्तो ॐ मा जपतावमेनोन्दमवातजूतो यो अभिरचति त्मना प्रजाः
कपुरुधाभिराजते उद्वितीयं जातवेदसं देवं वहन्ति केतवः विश्वे विश्वाय सूर्यं माजेना पावकचक्षसा अनो त्वं वरुणपश्यसि दैव्यावद्धर्यो आगत गुंग्रथेन सूर्य त्वचा एतान्वन्गधा पूर्वधा विश्वधेय दर्गधा विश्वधे तन्वन्गधा अयं धेनश्चित्रं देवानां तन्वन्गधा पूर्वधा विश्वधेमथा ज्येष्ठदा तिम्बरैकदघुं सर्वे राम्मा प्रते चैनं व्रजनन्दे हसे ध्वनिमासो जयन्तो मनुयासो वर्धसे अयं धेनश्चोदयत पृष्णिगर्भा ज्योतिर्जरायु रजसो विमाने इमा पागुं संगमे सूर्यस्य सुन्न विप्रामतिभिरिहन्ते चित्रं देवानामुदगादनीकम् वृधवे अन्तरिक्ष गुं सूर्यात्मा जगत सुखश्च आन इडा वेर्विदथे सुसि वैश्वानरः सविता देव एतो अपि यथा जुभानो मत्सधानो विश्वं जगदभिवित्रे मणिकां जगत्त कच्चवित्र अभि सूर्य सर्वं तदिन्द्र ते वसे तरणीर्विश्वदर्शतो ज्योतिष्कृदस् माभाषिरोचनमाता सूर्यत्वं देवस्तन्महित्वं मध्यार्कर्तोर्वितत गुंसं जभार यदेदयुक्त हरितः साधस्साधान्नातिवासनुते हेमसमये धन्मित्रस्य वरुणस्य वीजसे सूर्यो रूपं क्रीडतु ते रूपसे अनन्तमन्यदुषदस्य पायः तिष्ठन् धन्धरं धिमहरन्ति असे सूर्यवरदित्य मह असे महस्ते सत्व महिमा मनुष्य देव मह असे भट सूर्य स्रव मह असे सत्नाम देव मह असे मन महादेवानाम सूर्य पुरोहित विभो ज्योतिरधाव्यम् श्रायन्त इव सूर्यं विश्वे दिवसस्य जनमान ओजसा प्रतिभागं न देदिं मद्य देवा उदित सूर्यस नरगुंहसः पितृतादिवस्यातां न मित्र भरुण वामहं दामदिदिहि सिन्धुः पृथिवी उदद्योः आकृष्णेन रजसा वर्तमानो निवेशयन्नं धृतमतं च हिरण्येन सविदारथेन देयो याति भुवनानि पश्यन्न हि ओम् ओम भो ओम भुवः ओम स्वः ओम नमस्ते रुद्रमान्वा उदोदय कवे नमः बाहुव्यां मुदते नमः याते रुद्रसेवा घोरा भावकाशिनि तया नस्तनवा सन्दमया गिरिसन्द यामि कुं गिरिसन्दहस्ते विवर्जस्तवे एवं शिहे पुरुघं जगदा शिवेन वचसा त्वा गिरिसाक्षा वदामसि यथा नः सर्वविद जगवन्समागुं सुमन ेभ्यो विषका अहि च सर्वाभ्यं सुजातु धान्यो धराजिः परा सुवा असौ जास्ताम्रो अरुणौदा बभ्रुः सुमङ्गला चैन गुंरुद्र अभितो दिक्षुश्रिताः सहस्रसो वैका गुं महे असौ जो ग्रीव विलोहिता
उदयन गोपा दृशन दृशनुदार्य समृण सहस्राक्षाय अधौ जे अश्वासमानो हम देव्यो करं नमः प्रमोञ्जलन्न यास्ते हस्तै भवः हस्तेव भूवते धनुहोदया स्म विश्वदस्तम परिते धनवानो हे तिरस्मान अधो या इकुदस्तावरे अस्मेन निधे मृतम अवदता धनुष्टां आसते कुदे निशीर्या ेभ्यो हरिकेशेभ्यः पशूनां बदये नमो नमः सपिञ्जरमते पतीनां बदये नमो नमो हरिकेशायोपवीतेन पुत्राणां बदये नमो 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 भवतः च जगतां बदये नमो नमो रुद्राया तथायिने रुद्राणां नमो नमो याहञ्जैवनानां बदये नमो नमो रोहिताय अस्तपये वृक्षाणां बदये नमो नमो भुवन्तये वारि औपदीनां बदये नमो नमो मां बदये नमो नम उदये ग्रोयाग्रं दयते प्रतीनां बदये नमो नमः कृष्णाय तयां नमः धावते सत्त्वानां दधये नमो नमः सन्मानाय निव्याधिना आद्याधिनीनां बदये नमो कुभाय सेनानां बदये नमो नमो नीचे रवे परिचरायानां बदये नमो नमो जय हो बदये नमो नमः मिला के बोलिए मिला के सब कोई बोलिए नमो नमो एको नमो नमो आत्मा नमो नमः नमो नमः
नमो नमो महादेव अर्भके व्यचवो नमो नमः वृद्धाय च वृद्धे च नमो याय च प्रथमाय च नमः आसवे च गिराय च नमः सिद्ध्याय च सेव्याय च नमः ऊर्म्याय च वसम्याय च नमो नादेयाय च देव्याय च नमो ज्येष्ठाय च निष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च अपगल्भाय च नमो जरन्याय च बुधन्याय च नमः सौम्याय च राम्याय च क्षेम्याय च नमः श्रोत्याय च वसन्याय च नमः भूर्याय च खल्याय च नमो वाण्याय च नमः श्रवाय च प्रतिश्रवाय च नमः सूराय च वभेदिने वभेदिने च नमो बिल्विने च कवचिने च नमो वर्मिणे च वरोधिने च नमः श्रुताय श्रुतसे दाहनन्याय च नमो धिष्णवे प्रमिषाय च नमो निखङ्गिणे चेखुधिमते च नमः धिष्णवे सुधाय च सुधन्वने च नमः श्रुत्याय च पत्याय च नमः ध्याय च निभ्याय च नमः कोल्याय च रम्याय च नमो नादेयाय च देव्याय च नमः गोप्याय च वट्याय च नमो चातप्याय च नमो मेध्याय च वेदुत्याय च नमः य च नमो करेम्याय च नमो वासुपाय य च नमः सोमाय च रुद्राय च नमः साम्राय चारुणाय च नमः च पशुपतये च नमः गाय हन्द्रे जहनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमः संभवाय च मयो भवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च सिकत्याय च नमः
वर्धने पुलस्ताये च नमः इर्याय च प्रपद्याय च नमो व्रजाय च रोषाय च नमः संध्याय च हृदयाय च नमो हृदयाय च निविप्याय च नमः कस्याय च गह्वरेशाय च नमः सुस्याय च हरित्याय च नमः पागुंसव्याय शरद्याय च नमो लोप्याय चोलप्याय च नमः भूर्याय च सूर्याय च नमः वर्णाय च वर्णसदाय च नमः उदगुरमाणाय च अखिलते च नमः आखिदते च प्रखिदते च नमः एको कृद्भो धनुषा कृद्भयो च नमो वः करिकेभ्यो देवानाघुं हृदयेभ्यो नमो विश्लेषकेभ्यो नमो विश्लेषकेभ्यो नमः आनीर्हदेभ्यः आसां प्रजानां मेघां वसूनां किञ्चनामत इमा रुद्रात्तवसेकवर्धिने जयद्वीराय प्रभरां महे समधिस्पदे चतुष्पदे विश्वं कुशं ग्रामे अस्मिन् धातुरं मा भव श्रीरामधवयतनयाय मृडम मृडुतमासियोतमासियो न भव परमे मृच्छायुधं निधाय कृते आचार मृणाकम् सागं सहस्रयोजने वधनमानि तनमसि सागं सहस्रयोजने वधनमानि तनमसि नीलकि स्थितिकण्डादिवं रुद्रा उपसिदः ते सागं सहस्रयोजने वधनमानि